ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ गणानां त्वा गणपतिगं हवामहे कविं कवीनाम् उपमस्रवस्तवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनः शृण्वन्नोतिभिः सीदसादनम्। ॐ महागणाधिपतये नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। ताम् आवह जातवेदो लक्ष्मीम् अनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमत्यां हस्तिनादप्रबोधिनीं श्रियं देवीं उमह्वये श्रीर्मा देवीर्जुषदाम्। कांसोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो बह्वये श्रियम्। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टाम् उदारां तां पद्मिनीं ईं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तमसो अधिजातो वनस्पतिस्त्ववृक्षोदबिल्वः तस्य फलानि तपसा नुदन्तु मायान्द्रयाश्च बाह्याः अलक्ष्मीः। उभैतु मां देवसखकीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृत्तिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीर्नाशयाम्यहम्। अबोधिम् असंवृत्तिम् च सर्वां निर्णृत मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीगं सर्वभूतानां तामिहो बह्वये श्रियम्। मनसः काममागोतिं वासः सत्यमसीमहि पशूनागं रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजाभूता मयि सम्भवः कर्दम श्रियं वाचय मे कुले मातरं पद्ममालिनीम्। आभसृजन्तु सिग्धानि शिक्लेदवश मे गृहे निज देवीं मातरं श्रियं वाचय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। आर्द्रां यत्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। ताम् आवह जातवेदो लक्ष्मीम् अनपगामिनीम्
यस्यां हिरण्यं प्रबोधं गावो दास्योश्वान् विन्देयं पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् यच्छुचिप्रयदो भूत्वा जुहुयाद्दाज्यमन्वहम् श्रियः पञ्चदशच्चन्द्र श्रीकामः सततं जपेत् आनन्दकर्तमच्छैव चिक्लीद इति विश्रुताः ऋषयस्ते त्रयः प्रोक्ता स्वयं श्रीरे देवि देवता पद्मासने पद्म ऊरु पद्माक्षि पद्मसम्भवे त्वं भजस्व पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायी चकोदायी धनदायी महाधने धनं मे जुषधां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तत्वाजाभिघोरधम् प्रजानां भवसि माता आयुष्मन्दं करोतु माम् चन्द्रावां लक्ष्मीं ईशानां सूर्यावां श्रियमीश्वरीं चन्द्रसूर्याग्निशर्वावां श्रीमहालक्ष्मीरुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुधे वैनदेयं सोमं भिपदु वृत्रः सोमं धनस्य सोमिनो मह्यं दधातु सोमिनी न क्रोधो न च माच्छर्यं न लोभो न अशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् तथा वर्षन्तु देवि भावरिदिवो अप्रस्य व्यत्युदः रोहन्तु सर्वबीजान्यः ब्रह्मद्विषोदहे पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलाय दाक्षि विश्वप्रिये विष्णुमनुकूले ध्वत्पादपद्मं मयि सन्निधत्स्वाः या सा पद्मासनस्था विपुलकटी पद्मपत्राय दाक्षी गम्भीरावर्तनाभिस्तनवरणमिदा शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैर्नित्यं सा पद्महस्ता मम वसत् गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां योगैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधराम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वतीः श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौ भाषमवीलिपुत्रां करैर्वहन्तीं कमलासनस्ताम् बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बाम् जगदीश्वरीं ताम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते
क्षीरेण स्नापिते देवी चन्दनेन विलेपिते बिल्वपत्रार्चिते माता दुर्गेऽहं शरणं गतः श्रीसूक्तविधानं सम्पूर्णम् ॐ शान्ति शान्ति शान्तिः हरिः ॐ